हरिनागरिनीलैश्च प्रदियत्नवतीं सदा अयत्नलप्यनिर्वाणाम् आश्रये मणिपादुकां सौरे विहारमणिदर्पणं विहारमणितर्पणं प्रसत्तिरिवसंस्थानं पदत्राणमुभस्मगे कल्याणप्रकृतिं वन्दे भजन्तीं काञ्जनश्रियं पदार्कां पादुकां सूरे पदयेव निवेशितां सृष्टाम्बोमा भूमावनन्देन नित्यं शेषसमातिना अगं संभावयामि त्वाम् आत्मानमिव पादुके प्रवत्ते पादुकारूपं प्रणवस्य कलाद्वयं भोतमिदमितं यस्मिन् आनन्दस्याभितत्पदम् अनोरणीयसीं विष्णो महतो अभिमहीयसीम् प्रबत्ये पादुकां नित्यां तत्पदेनैव संहिताम् उदक्रयन्त्रिकां वन्दे पादुकां यन्निवेशनात् उबर्यविपदं विष्णो प्रत्यादिष्टप्रसादनम् सूचयन्तीं स्वरे काभि सरस्वतीम् आश्रये सौरिपादुकां कलासु काष्ठामातिष्ठन् भूम्नि सम्बन्धिनामपि पादुकारङ्गधुर्यस्य भरदारात्यदां गता पितौ प्रवृत्ते यद्रव्यं गुणसंस्कारनामभिः श्रेयसादनमां तत्पदत्रं तदास्तु मे प्रदिष्टां सर्वचित्राणां प्रबत्ये मणिपादुकां विचित्रजगदादारो विष्णुर्यत्र प्रदिष्टितः प्रभत्ये पादुकां देवीं परविद्यामिव स्वयम् यामर्भयति दीनानां दहमानो जगद्गुरुः उभाख्यातां तदा त्वेन वसिष्ठात्यैर्मघर्षिभिः उभाय बलयो काष्ठाम् उभास इति श्रीकवितार्किकसिंहाय सर्वदन्त्रस्वतन्त्रस्य श्रीवेङ्कटनाथस्य वेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथपादुकासहस्रे अग्रमणिमालास्तोत्रं समाप्तं कवितार्किकसिंहाय कल्याणगुणशालिनी श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः अणीन् रामानुजदासन् लोका समस्ता सुखिनो भवन्तु सर्वे जनाः सुखिनो भवन्तु